नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये सहकरणवित्तालयाः स्थिरनिधिनिक्षेपरूपेण स्वीकृतानां निक्षेपाणां कृते उच्चतमवृद्धिं प्रदातुं निश्चिताय सेवनसहकरणवित्तालयाः नगरसहकरणसङ्घाः प्राथमिककार्षिकविकसनसङ्घाः प्रादेशिक सहकरण वित्तालयाः कार्षिक विकसन सहकरण संघाः अभिभाव्य सर्वेषां वित्तालयानां कृते नूतना वृद्धिः प्राबल्ये भविता। 15 दिनात् आरभ्य 45 दिनेषु पर्यन्तं 6.25% 40 दिनेषु 90 दिनपर्यन्तं 6.75% पूर्ववृद्धिविषये परिवर्तनं नास्ति। द्विवर्षादुपरि वृद्धिविषये क्रियमाणविषयस्य व्याजदरः 8% 10 रूपेण वर्धनं कृतमस्ति च। वयोवृद्धानां कृते स्थिरनिक्षेपाणां वर्धमानकालवृद्धिना साकं 50% च प्रदातुं निश्चिताय भारतराष्ट्र बृहत्तम सार्वजनीन वित्तालयः SBI वित्तालयः इंटरनेट द्वारा क्रियमाणे कर्मनिर्वहणे सेवनकरः स्वीकर्तुं निश्चिताय वर्तमानकाले 5 लक्षं यावत् ऑनलाइन IMPS द्वारा कर्मनिर्वहणं निःशुल्केन एव कर्तुं शक्यते। किन्तु फेब्रुवरी मासस्य 15 दिनात् आरभ्य 25 रूप्यकादुपरि ऑनलाइन द्वारा प्रेक्षमाणवित्तस्य लघुवित्तं शुल्करूपेण दातव्यमिति SBI अधिकृताः न्यवेदयन्। 25 रूप्यकादि 1 लक्षं रूप्यकाणि यावत् 2 रूप्यकाणि अधिकवस्तुसेवाकरः 2 लक्षं यावत् 6 रूप्यकाणि वस्तुसेवाकरः 2 लक्षात् 5 लक्षं यावत् 10 रूप्यकाणि अधिकं वस्तुसेवाकरः च दातव्यमिति SBI संघः निवेदयति स्म। धन्यवादः।